संस्कृतेश्चैव अङ्गमेकमस्ति उपासनापराः यात्रोत्सवाः। आषाढमासे प्रवर्तिते सति भारतस्य प्राच्यां प्रतीच्यां च दिशि लोकप्रसिद्धयात्रोत्सवद्वयं विशेषेण भजमानं कीर्त्यास्पदम्। तत्र पूर्वस्यां पुरीनगर्यां भगवतो जगन्नाथस्य वार्षिकी रथयात्रा व्यापकस्तरे लोकेभ्यः श्रद्धास्रोतैव वर्तते। अपरतः प्रतीच्यां च प्रतिष्ठिता भगवतः पाण्डुरङ्गस्य सुख्याता वारी इति नाम्नी पण्डरपुरयात्रा श्रद्धालुचेतांसि सम्मोहयति प्रतिवर्षम्। ओडिशा राज्ये पुरीनगर्यां विश्वविश्रुते परमपावने पुरुषोत्तमक्षेत्रे श्रीमन्दिरे प्रतिवर्षम् आषाढशुक्लपक्षस्य द्वितीयतिथौ श्रीजगन्नाथस्य जगत्प्रसिद्धः नवदिवसव्यापी रथयात्रा महोत्सवः महासमारोहपूर्वकं समनुष्ठीयते। दारुब्रह्म विग्रह रूपेण महाप्रभुः श्रीजगन्नाथः अग्रजेन श्रीबलभद्रेण अनुजया देवी सुभद्रया च साकं सुदर्शनचक्रसमेतं रत्नसिंहासनसमासीनः देशविदेशेभ्यः समवेतैः बृहन्मातृकैः भक्तजनैः समाराध्यते। देशविदेशेभ्यः सर्वेऽपि जनाः आगत्य अत्र एकीभवन्ति, सर्वे एकीभूताः भवन्ति, एकत्वं समत्वमेव अत्र प्रतीकत्वेन स्वीक्रियते। इतिहासकथादिभिः ज्ञायते यत् पुराकाले विष्णुभक्तेन अवन्ती नरपतिना इन्द्रद्युम्नेन दक्षिणमहोदधितटे पुर्यां जगन्नाथमन्दिरं विनिर्मितम्। तस्य धर्मपत्नी आसीत् महाराज्ञी गुण्डिचा। परम्परायां राज्ञी गुण्डिचा श्रीजगन्नाथादीनां मातृश्वसा इति निगद्यते। श्रीबलभद्र सुभद्रा जगन्नाथानां दारुविग्रहाः स्वस्वरथेषु समारूढाः श्रीमन्दिरात् मातृश्वसुः मन्दिरं गच्छन्ति। तत्र नवदिनात्मकनिवासानन्तरम् आषाढशुक्लदशम्याम् एते त्रयोऽपि देवताविग्रहाः श्रीमन्दिरं प्रति निवर्तन्ते। ततोऽग्रिमदिने च देवशयिनी एकादश्यां चतुर्मासावधये योगनिद्राधीनाः भवन्ति। विष्णुरूपो भगवान् जगन्नाथः अग्रजानुजाभ्यां साकं सर्वसाधारणजनानां दर्शननिमित्तं प्रतिवत्सरं स्वयमेव मन्दिरात् बहिरागत्य मुक्तव्योमतले रथारूढो विराजते। अनाथनाथोऽयं जगन्नाथस्वामी नयनपथगामी भवतु मे। प्रतिवर्षम् अस्मिन्नेव कालावधौ अर्थात् आषाढशुक्लपक्षे एकादश्यां तिथौ पण्ढरपुरे महान् जनसागरः न भक्तिसागरः समुदैति। आषाढीवारी इति अस्ति अस्य एकविंशतिदिनात्मकस्य भक्तियात्रोत्सवस्य नाम। स्वीयाराध्यदेवस्य दर्शनपुण्यमधिगन्तुं नियमितरूपेण वारं वारं श्रद्धया सातत्येन च दीर्घकालपर्यन्तं गमनं नाम वारी। न तत्र वरदानापेक्षा न चैव वा भौतिकसुखापेक्षा, आसेव्यते केवलं भक्तिवासः। आळन्दीतीर्थक्षेत्रात् सन्तश्रेष्ठज्ञानेश्वरस्य, देहूतीर्थक्षेत्रात् च सन्ततुकारामस्य पादुका सन्नयनपूर्वकं भक्तवृन्दैः सुदूरं पण्ढरपुरं यावत् प्रदीर्घपदयात्रा अनुष्ठीयते। समाजस्य नानावर्गीयाः जनाः वारियात्रां विदधति। तालमृदङ्गवीणावाद्ययुतैः भक्तिगानैः हरिकीर्तनानन्देन नृत्यतां गायताम् आबालवृद्धानां समवायैः अश्वक्रीडाभिः
रङ्गावली विलसितेयं वारियात्रा पण्ढरपुरं सम्प्राप्य इन्द्रायणी नद्यां सुस्नानपूर्वकं स्वकिल्मिषान् अपनीय परब्रह्मस्वरूपिणः पाण्डुरङ्गस्य पावनदर्शनपूर्वकं पूर्णताम् उपैति। वारी नाम कायिकवाचिकमानसिकतपसां सङ्घातः। वारी नाम सामाजिकभेदाभेदान् अविगणय्य एकं सत् इति तत्त्वस्य सर्वभूतानुभूतिः। शिवं शान्तमीड्यं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं।